न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथा न जाने मुद्रस्ते तदपि च न जाने विलपनं परं जाने मतस्त्वदनुसरणं क्लेशहरणम्। विधेरज्ञानेन द्रविण विरहेणालसतया विधेया शक्यत्वात् तव चरणयोर्याचूतिरपु तदेतत् क्षन्तव्यं जननि सकलोद्धारिणि शिवे। कुपुत्रो जायत क्वचिदपि कुमाता न भवति विधेज्ञानेन द्रविण विरहेणालसतया विधेया शक्यत्वात् तव चरणयोर्याचूतिरभूत् तदेतत् क्षन्तव्यं जननि सकलोद्धारिणि शिवे। कुपुत्रो जायत क्वचिदपि कुमाता।